रातिरवीनो निवर्ततां देवानागुं सद्यमुपसे दिमा वयं देवा न आयुः प्रतिरन्तु जीवसे तान् पूर्वया निविदाहु महे पयम् भगम् मित्रमदितिम् दक्षामस्त्रिधम्म अर्जमणम् वरुणगुं सोमश्विन सरस्वती नः सुभगा मयस्तरता तन्नो वातो मयो बुभेकज तन्माता पृथिवी तत्पिरादियौः तद्ग्रावाणः सोमसुतो मयो भुवस्तदश्विना शृणुतम् धिष्ण्या युवम् तमीशानम् जगतस्तस्तु खत्पतिम् धियम् जिन्वमवसेहु महे वयम् पूगानोच्यथा वेदसा मद्वृधे रक्षिता पायुरदब्धः स्वस्त ये स्वस्ति न इन्दरो मृधश्रवाः स्वस्ति नः पूखा विश्ववेदाः स्वस्ति नस्तारिक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहत्पतिर्दधातु पृखदश्वा मरुतः वृष्णिमातरः शुभं यावानो विदधे सुजग्मयः अग्निर्दिवा मनवः सूरदक्षको विश्वे नो देवा अवसागमन्निह भद्रम् कर्णेभिः शृणुयाम देवा भद्रम् पश्येमाक्षव्रियजतराः स्थिरैरङ्गै तुष्टो वागुम् सस्तानोऽभिर्व्यशेमहि देवहित यदायुः शतमिन्नु शरदो अन्तिदेवा यत्र नश्चक्राजरसन्तनूनाम् उतरासो यत्र पितरो भवन्ति मानो मदियारीरिगदा युर्गन्तोः अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनितवम् द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवा शान्तिर्ब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि यतो जतः समीहसे ततो नो अभयम् कुरु सन्नः गुरु व्रजाभ्यो भयम् नः पशुभ्यः विश्वानि देव सवितद्दुरिता निपरासुव यद्भद्रान् तन्न आसुव।